कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे गह्वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टतो विजयते गोपालचूडामणि विनियोगः ॐ अस्य श्री गोपालशतनाम स्तोत्रस्य नारद ऋषिः अनुष्टुप्-छन्दः श्रीगोपालः भगवान् देवता श्रीगोपालप्रीत्यर्थे शतनाम पाठे विनियोगः। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदप्रेम प्रवीणा परमाकृते करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोघ घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कवि कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केश कलिकल्मषनाशनः कृपालु करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्ववेदविदां प्रभो वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभो विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीरजनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशीराशानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम् श्रीगौरीहरसंवादे श्रीगोपालशतनामस्तोत्रम्। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृत प्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदप्रेम प्रवीणा परमाकृते करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोघ घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कवि कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केश कलिकल्मषनाशनः कृपालु करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्ववेदविदां प्रभो वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभो विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः
धनेशो धनदो धन्वी धीरो धीर्जनप्रियः धराशोकप्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो ऋषज्ञो हृदयास्पदः रसिको राषदो राशीराशानन्दकरो रसः राधिका राधितो राधा प्राणे स प्रेमसागरः नाम्ना शतं समासेन तौ स्नेहात् प्रकाशितम् श्रीगौरीहरसंवादे श्रीगोपालसतनामस्तोत्रम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृतप्राणधारक पतितानन्दनो नन्दी नन्दी सह कंससूदनः नारायणो नरत्राता नरकारणवतारक नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदप्रेमप्रवीणा परमाकृते करुणः करुणानाथ कैवल्यसुखदायक कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोघ घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कवि कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिः केश कलिकल्मषनाशनः कृपालु करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्ववेदविदां प्रभु वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभु विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीर्जनप्रियः धराशोकप्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो ऋषज्ञो हृदयास्पदः रसिको राषदो राशीराशानन्दकरो रसः राधिका राधितो राधा प्राणे स प्रेमसागरः नाम्ना शतं समासेन तौ स्नेहात् प्रकाशितम् श्रीगौरीहरसंवादे श्रीगोपालसतनामस्तोत्रम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृतप्राणधारक पतितानन्दनो नन्दी नन्दी सह कंससूदनः नारायणो नरत्राता नरकारणवतारक नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदप्रेमप्रवीणा परमाकृते करुणः करुणानाथ कैवल्यसुखदायक कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोघ घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कवि कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिः केश कलिकल्मषनाशनः कृपालु करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्ववेदविदां प्रभु वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभु विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीर्जनप्रियः धराशोकप्रदो धाता दुर्धरान्तकरो धरः रमानाथो रमानन्दो ऋषज्ञो हृदयास्पदः
रसिको राषदो राशीराशानन्दकरो रसः राधिका राधितो राधा प्राणे स प्रेमसागरः नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम् श्रीगौरीहरसंवादे श्रीगोपालसतनामस्तोत्रम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृतप्राणधारकः पतितानन्दनो नन्दी नन्दीसः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदप्रेम प्रवीणा परमाकृते करुणः करुणानाथ कैवल्यसुखदायक कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोघ घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कवि कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केश कलिकल्मषनाशनः कृपालु करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्ववेदविदां प्रभु वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभु विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीर्जनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राषदो राशीराशानन्दकरो रसः राधिका राधितो राधा प्राणे स प्रेमसागरः नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम् श्रीगौरीहरसंवादे श्रीगोपालसतनामस्तोत्रम् ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृतप्राणधारकः पतितानन्दनो नन्दी नन्दीसः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदप्रेम प्रवीणा परमाकृते करुणः करुणानाथ कैवल्यसुखदायक कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोघ घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कवि कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केश कलिकल्मषनाशनः कृपालु करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्ववेदविदां प्रभु वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभु विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीर्जनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राषदो राशीराशानन्दकरो रसः राधिका राधितो राधा प्राणे स प्रेमसागरः नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम्
श्रीगौरीहरसंवादे श्रीगोपालसतनामस्तोत्रम्। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृतप्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदप्रेम प्रवीणा परमाकृते करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोघ घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कवि कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केश कलिकल्मषनाशनः कृपालु करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्ववेदविदां प्रभो वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभो विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीर्जनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशीराशानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम्। श्रीगौरीहरसंवादे श्रीगोपालसतनामस्तोत्रम्। ॐ गोपालो गोपतिर्गोप्ता गोविन्दो गोकुलप्रियः गम्भीरो गगनो गोपी प्राणभृतप्राणधारकः पतितानन्दनो नन्दी नन्दीशः कंससूदनः नारायणो नरत्राता नरकारणवतारकः नवनीतप्रियो नेता नवीनघनसुन्दरः नवबालकवात्सल्यो ललितानन्दतत्परः पुरुषार्थप्रदप्रेम प्रवीणा परमाकृते करुणः करुणानाथ कैवल्यसुखदायकः कदम्बकुसुमावेशी कदम्बवनमन्दिरः कादम्बी विमदामोघ घूर्णलोचनपङ्कजः कामी कान्तकलानन्दी कान्तः कामनिधि कवि कौमुदकी गदापाणिः कवीन्द्रो गतिमान् हरः कमलेशः कलानाथ कैवल्यः सुखसागरः केशवः केशिहा केश कलिकल्मषनाशनः कृपालु करुणासेवी कृपोन्मीलितलोचनः स्वच्छन्दः सुन्दरः सुन्दरः सुरवृन्दनिसेवितः सर्वज्ञः सर्वदोदाता सर्वपापविनाशनः सर्वाह्लादकरः सर्ववेदविदां प्रभो वेदान्तवेद्यो वेदात्मा वेदप्राणकरो विभो विश्वात्मा विश्वविद् विश्वप्राणदो विश्ववन्दितः विश्वेश शमनस्त्राता विश्वेश्वरसुखप्रदः विश्वदो विश्वहारी च पूरकः करुणानिधिः धनेशो धनदो धन्वी धीरो धीर्जनप्रियः धराशुकप्रदो धाता दुर्धरान्तकरोधरः रमानाथो रमानन्दो रसज्ञो हृदयास्पदः रसिको राशदो राशीराशानन्दकरो रसः राधिका राधितो राधा प्राणेश प्रेमसागरः नाम्ना शतं समासेन तव स्नेहात् प्रकाशितम्। श्रीगौरीहरसंवादे श्रीगोपालसतनामस्तोत्रम्।